अथ शिष्यस्थलम् शासनीयो भवेत्यस्तु शासनीयो भवेत्यस्तु परकायेन सर्वदा कायेन सर्वदा तत्प्रसादातु मोक्षार्थी तत्प्रसादातु मोक्षार्थी सशिष्य इति कीर्तितः सशिष्य इति कीर्तितः भावो यस्य स्थिरो नित्यम् भावो यस्य स्थिरो नित्यम् मनो वा कर्मभिः मनोवाकाय कर्मभिः गुरौ निजे गुणोदारे गुरौ निजे गुणोदारे सशिष्य इति गीयते सशिष्य इति गीयते शान्तो दान्तस्तपशीलः शान्तो दान्तस्तपश्शीलः सत्यवाक्समदर्शनः सत्यवाक्समदर्शनः गुरौ शिवे समानस्थः गुरौ शिवे समानस्थः सशिष्याणामि होतमः सशिष्याणामि होतमः हो गुरुमेव शिवं पश्ये गुरुमेव शिवम् पश्येत् शिवमेव गुरुं तथा शिवमेव गुरुं तथा नैतयोरन्तरम् किञ्चित् नैतयोरन्तरम् किञ्चित् बिजानीया द्विचक्षणः बिजानीया द्विचक्षणः शिवाचारे शिवध्याने शिवाचारे शिवध्याने शिवज्ञाने च निर्मले शिवज्ञाने च निर्मले गुरोरादेशमात्रेण गुरो देशमात्रेण परामिष्ठामवाप्नुयात् परामिष्ठामवाप्नुयात् ब्रह्माण्डबुद्बुदोद्भूतम् ब्रह्माण्ड कवलयत्याशु गुरोः कवलयत्याशु कटाक्षवडवानलः कटाक्षवडवानलः गुरोः कटाक्ष गुरोः कटाक्षवेधेन शिवो भवति मानवः शिवो भवति मानवः रसवेधाद्यथा लोः रसवेधाद्यथा लोह हे मतां प्रतिपद्यते हे मतां प्रतिपद्यते न लङ्घयेत् गुरो लङ्घये गुरो राज्ञा ज्ञानमेव प्रकाशयन् ज्ञानमेव प्रकाशयन् शिवासक्तेन मनसा शिवासक्तेन मनसा सर्वसिद्धिमवाप्नुयात् सर्वसिद्धिमवाप्नुयात् शिवादन्य Jagan Mid- ्या शिवादन्यज्जगन्मिथ्या शिवः संवित् स्वरूपकः शिवसंवित् स्वरूपकः शिवस्त्वमिति निर्दिष्ट शिवस्त्वमिति निर्दिष्टो गुरुणामुक्त एव सः गुरुणामुक्त एव सः गुरोर्लद्ध्वा महाज्ञानम् गुरोर्लद्ध्वा महाज्ञानम् संसारामय भेषजम् संसारामय भेषजम् संसारा मोदते यः सुखी शान्तः मोदते यः सुखी शान्तः सजीवन्मुक्तये वही सजीवन् मुक्तये वही इति शिष्यस्थलम्